तद्वपूर्णवकलाय कोमलं प्रेम दोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष संमुहुरन्वहं श्रियः मन्मथोन्मथितमानसाः क्रमात् त्वद्विलोकनरता कास्तवन सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तद्रष्टयः त्वद्गतेन मनसा मृगेक्षणा वेणुनादमुपकर्ण्य दूरतः तद्विलासकथया विरे मिरे काननान्तमितवान् भवानपि निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्तितः प्रत्यपूरयत वेणुनालिकां मारबाणदुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलम् द्रावणं च दृषदामपि प्रभो तावकं वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवम् तस्सितं तव परोक्षमप्यहो संविचिन्त्यमुहुर्वजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरीखगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन् आपिभेयमध कदा वेणुमुक्तरसशेषमेकदा दूरतोबत कृतं दुराशयेति आकुला मुहुरिमाः समामुहन् प्रत्यहं च पुनरित्तमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिहकृत्य मूढता रागस्तावत् जायते हि स्वभावात् मोक्षोपायो यत्नतः स्यान्न वा स्यात् सां तु एकं तद्द्वयं लब्धमासीत् भाग्यं भाग्यं पाहि वाताल एष नारायण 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 नार नारायण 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 श्री श्रीकृष्णार्पणमस्ति